त्रिदलम् त्रिगुणाकारम् त्रिनेत्रम् च त्रियायुधम् त्रिजन्म पाप एकबिल्वम् शिवार्पणम् त्रिशाखैः बिल्वपत्रैश्च अच्छिद्रैः कोमलैः शुभैः तव पूजाम् करिष्यामि एकबिल्वम् शिवार्पणम् कोटिकन्या महादानम् तिलपर्वतकोटयः काञ्चनम् शीलदानेन एकबिल्वम् शिवार्पणम् काशीक्षेत्रनिवासम् च कालभैरव प्रयागे माधवम् दृष्ट्वा एकबिल्वम् शिवार्पणम् इन्दुवारे व्रतम् स्थित्वा निराहारो महेश्वर नक्तम् हौष्यामि देवेश एकबिल्वं शिवार्पणम् रामलिङ्ग प्रतिष्ठा च वैवाहिक कृतम् तथा तटाकादि च सन्तानम् एकबिल्वम् शिवार्पणम् अखण्ड बिल्वपत्रम् च आयुतम् शिवपूजनम् कृतम् नाम सहस्रेण एकबिल्वम् शिवार्पणम् उमया सह देवेश नन्दिवाहनमेव च भस्मलेपन सर्वाङ्गम् एकबिल्वम् शिवार्पणम् सालग्रामेषु विप्राणाम् तटाकम् दशकूपयो यज्ञकोटिसहस्रश्च एकबिल्वम् शिवार्पणम् दन्तिकोटिसहस्रेषु अश्वमेधशतक्रतौ कोटिकन्या महादानम् एक बिल्वम् शिवार्पणम् बिल्वानाम् दर्शनम् पुण्यम् स्पर्शनम् पापनाशनम् अघोर पाप संहारम् एकबिल्वम् शिवार्पणम् सहस्रवेद पाठेषु ब्रह्मस्थापनमुच्यते अनेक व्रत शिवार्पणम् अन्नदान सहस्रेषु सहस्रोपनयनम् तथा अनेक जन्म एकबिल्वम् शिवार्पणम् बिल्वाष्टकमिदम् पुण्यम् यः पठेत् शिवसन्निधौ शिवलोकमवाप्नोति एक शिवार्पणम्